काननं भूतगणादिसेवितं कपित्तजम्बूफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वर पादपङ्कजम्। सदा बालरूपापि विघ्नाद्रिहन्त्रि महादन्ति वक्त्रापि पञ्चास्य मान्य विधीन्द्रादिमृग्या गणेशाभिरामे विदत्तां श्रियं कापि कल्याणमूर्तिः। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। श्रीकण्ठो वददारयस्य वपुषा कल्क्यात्मनेवाच्युतः श्रीमान् अप्पय्य दीक्षितो विजयते श्रीखण्डविद्या गुरुः। वेदो हरीश्वरस्तुत्या विहर्त्रीं विद्यभूधरे हरप्राणेश्वरीं वन्दे हन्त्रीं विबुधविद्विषाम्। अभ्यर्थनेन सरसीरुहसम्भवस्य त्यक्त्वादिता भगवदक्षिविधानलीला विश्वेश्वरी विपदपागमने पुरस्ताद् माता ममास्तु मधुकैटभयोर्निहन्त्री। प्राग्निर्जरेषु निहितैर्निजशक्तिलेशैः एकीभवद्विरुदिता अखिल लोकगुप्तैः सम्पन्नशस्त्रनिकरा च तदायुधस्तैः माता ममास्तु महिषान्तकरी पुरस्तात्। प्राणेयसैनतनया तनुकान्ति सम्पद्घोषोदिता कुवलयज्ज विचारुदेव नारायणी नमदवीप्सितकल्पवल्ली सुप्रीतिमावहतु शुम्भनिशुम्भहन्त्री। विश्वेश्वरीति महिषान्तकरीति यस्या नारायणीत्यपि च नामभिरङ्कितानि सूक्तानि पङ्कजभुवाच सुरर्षिभिश्च दृष्टानि पावकमुखैश्च शिवां भजेताम्। उत्पत्तिदैत्यहननस्तवनात्मकानि संरक्षकाण्यखिलभूतहिताय यस्याः सूक्तान्यशेष निगमान्तविदः पठन्ति तां विश्वमातरो अजस्र अभीष्टवीमि। ये वै प्रचित्त पुनरुत्थितशुम्भमुख्यैः दुर्भिक्षघोरसमयेन च कारितासु आविष्कृतास्त्रिजगदार्तिषु रूपभेदाः तैरम्बिका समभिरक्षतु मां विपद्भ्यः। सूक्तं यदीयमरविन्दभवादिदृष्टम् आवर्त्य देव्यनुपदं सुरथः समालिः
द्वावप्यवापदुरभीष्टम् अनन्यलभ्यम् ताम् आदिदेवतरुणीम् प्रणमामि देवी माहिष्मती तनुभवं च रुरुं च हन्तुम् आविष्कृतैर्निजरसादवदारभेदैः अष्टादशाहत नवाहत कोटिसङ्ख्यैः अम्बा सदा समभिरक्षतु मां विपद्भ्यः एतच्चरित्रमखिलं लिखितं हि यस्याः सम्पूजितो सदनैव निवेशितो वा दुर्गं च तारयति दुस्तरमप्यशेषम् श्रेयः प्रयच्छति च सर्वमुमां भजेता यत्पूजनस्तुति नमस्कृतिभिर्भवन्ति प्रीताः पितामह रमेशहरात्रयोऽपि तेषामपि स्वकगुणैर्ददति बभूंषि ताम् ईश्वरस्य तरुणीं शरणं प्रपद्ये कान्तारमद्य दृढलग्नतया वसन्ना मग्नाश्च वारिधिजमे रिपुभिश्च रुद्राः यस्याः प्रपद्य शरणो विपदस्तरन्ति सा मे सदास्तु हृदि सर्वजगत्सवित्री वन्दे वधे महति मृत्युभये प्रसक्ते वित्तक्षये च विविधे च महोतापे यत्पादपूजनमिह प्रतिकारमाहुः सा मे समस्तजननी शरणं भवानी बाणासुरप्रहित पन्नगबन्धमोक्षः तद्बाहुदर्पदलनादुषया च योगः प्राद्युम्निना धृतमलभ्यतयत्प्रसादात् सा मे शिवा सकलमपि अशुभं शृणोतु पापः पुलस्त्यतनयः पुनरुत्थितो माम् अद्यापि हर्तुमयमागत इत्युदीतम् यत्सेवनेन भयमिन्दिरयावधूतम् ताम् आदिदेवतरुणीं शरणं गतोऽस्मि यद्ध्यानजं सुखमवाप्यमनन्तपुण्यैः साक्षात्तम् अच्युतपरिग्रहमाश्ववापुः गोवाङ्गनाखिल यदर्शन पुण्यमात्रात् सा मे सदा भगवती भवतु प्रसन्ना रात्रिं प्रपद्य इति मन्त्रविदः प्रपन्नान् उद्बोध्य मृत्यवधिमन्यफलैः प्रणोद्य बुद्ध्वा च तद्विमुखताम् प्रतनौ नयन्ति आकाशवादिजननी जगतां भजेता देशकालेषु दुष्टेषु दुर्गा चन्द्रकलास्तुतिः सन्ध्ययोरनुसन्धेय सर्वापत्तिनिवृत्तये